नमस्ते। श्रीमद् भगवद्गीतायां प्रथम अध्याये अर्जुन विषाद योगे द्वितीयः श्लोकः। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। अथ अन्वयः। संजयः उवाच तदा राजा दुर्योधनः व्यूढं पाण्डवानीकं दृष्ट्वा तु आचार्यम् उपसंगम्य वचनम् अब्रवीत्। अस्य श्लोकस्य सारांशः इत्थं भवति। संजयः उवाच तदा दुर्योधन राजा युद्धाय सन्नद्धं पाण्डवसैन्यं पश्यन् द्रोणाचार्यं समीप्य इत्थम् उवाच। धन्यवादः।